श्रीदुर्गायै नमः। अथ श्रीदुर्गासहस्रनामस्तोत्रम्। देवी ध्यानम्। ॐ ह्रीं कालाभ्राभ्रां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखाम् शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम् सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृत्तां सेवितां सिद्धिकामैः। श्रीजयदुर्गायै नमः। ॐ शिवाथोमारमाशक्तिरनन्ता निष्कलामला शान्ता माहेश्वरी नित्या शाश्वता परमाक्षमा अचिन्त्या केवलानन्ता शिवात्मा परमात्मिका अनादिरव्यया शुद्धा सर्वज्ञा सर्वगाचला एकानेकविभागस्था मायातीता सुनिर्मला महामाहेश्वरी सत्या महादेवी निरञ्जना काष्ठा सर्वान्तरस्थापि चिच्छक्तिश्चात्रिलालिता सर्वा सर्वात्मिका विश्वा ज्योतिरूपाक्षरामृता शान्ता प्रतिष्ठा सर्वेशा निवृत्तिरमृतप्रदा व्योममूर्तिर्व्योमसंस्था व्योमधाराच्युतातुला अनादिनिधना मोघा कारणात्मकलाकुला ऋतुप्रथमजानाभिरमृतात्मसमाश्रया प्राणेश्वरप्रिया नम्या महामहिषघातिनी प्राणेश्वरी प्राणरूपा प्रधानपुरुषेश्वरी सर्वशक्तिकला कामा महिषेष्टविनाशिनी सर्वकार्यनियन्त्री च सर्वभूतेश्वरेश्वरी अङ्गदादिधरा चैव तथा मुकुटधारिणी सनातनी महानन्दा काशयोनिस्तथेच्यते चित्प्रकाशस्वरूपा च महायोगेश्वरेश्वरी महामाया सदुष्पारा मूलप्रकृतिरीशिका संसारयोनिः सकला सर्वशक्तिसमुद्भवा संसारपारा दुर्वारा दुर्निरीक्षा दुरासदा प्राणशक्तिश्च सेव्या च योगिनी परमाकला महाविभूति दुर्दर्शा मूलप्रकृतिसम्भवा अनाद्यनन्तविभवा परार्था पुरुषारणिः सर्गस्थित्यन्तकृच्चैव सुदुर्वाचा दुरत्यया शब्दगम्या शब्दमाया शब्दाख्यानन्दविग्रहा प्रधानपुरुषातीता प्रधानपुरुषात्मिका पुराणी चिन्मया पुंसामिष्टदा पुष्टिरूपिणी पूतान्तरस्था कूटस्था महापुरुषसंज्ञिता जन्ममृत्युजरातीता सर्वशक्तिस्वरूपिणी वाञ्छाप्रदानवच्छिन्न प्रधानानुप्रवेशिनी क्षेत्रज्ञा चिन्त्यशक्तिस्तु प्रोच्यते व्यक्तलक्षणा मलापवर्जितानादि माया त्रितयतत्त्विका प्रीतिश्च प्रकृतिश्चैव गुहावासा तथोच्यते महामाया नगोत्पन्ना तामसी च ध्रुवा तथा व्यक्ता व्यक्तात्मिका कृष्णा रक्ता शुक्ला ह्यकारणा प्रोच्यते कार्यजननी नित्यप्रसवधर्मिणी सर्गप्रलयमुक्ता च सृष्टिस्थित्यन्तधर्मिणी ब्रह्मगर्भा चतुर्विंश स्वरूपा पद्मवासिनी अच्युताह्लादिका विद्युद्ब्रह्मयोनिर्महालया महालक्ष्मी समुद्भाव भावितात्मा महेश्वरी महाविमानमध्यस्था महानिद्रासकौतुका सर्वार्थधारिणी सूक्ष्मा ह्यविद्धा परमार्थदा अनन्तरूपानन्तार्था तथा पुरुषमोहिनी अनेकानेकहस्ता च कालत्रयविवर्जिता ब्रह्मजन्माहरप्रीता मतिर्ब्रह्मशिवात्मिका ब्रह्मेश विष्णुसम्पूज्या ब्रह्माख्या ब्रह्मसंज्ञिता व्यक्ता प्रथमजा ब्राह्मी महारात्रिप्रकीर्तिता ज्ञानस्वरूपा वैराग्यरूपा ह्यैश्वर्यरूपिणी धर्मात्मिका ब्रह्ममूर्तिप्रतिश्रुतपुमर्थिका अपायोनि स्वयंभूता मानसी तत्त्वसम्भवा ईश्वरस्य प्रिया प्रोक्ता शङ्करार्धशरीरिणी भवानी चैव रुद्राणी महालक्ष्मीस्तथाम्बिका महेश्वरसमुत्पन्ना भुक्तिमुक्तिप्रदायिनी सर्वेश्वरी सर्ववन्द्या नित्यमुक्ता सुमानसा महेन्द्रोपेन्द्रनमिता शाङ्करीशानुवर्तिनी ईश्वरार्धासनगता माहेश्वरपतिव्रता संसारशोषिणी चैव पार्वती हिमवत्सुता परमानन्ददात्री च गुणाग्र्या योगदा तथा ज्ञानमूर्तिश्च सावित्री लक्ष्मी श्रीकमला तथा अनन्त। अनन्तगुणगम्भीरा नीलमणिप्रभा। सरोजनिलया गङ्गा योगिधेया सुरार्दिनी सरस्वती सर्वविद्या जगज्ज्येष्ठा सुमङ्गला। वाग्देवी वरदा वर्या कीर्तिः सर्वार्थसाधिका वागीश्वरी ब्रह्मविद्या महाविद्या सुशोभना। ग्राह्यविद्या वेदविद्या धर्मविद्यात्मभाविता स्वाहा विश्वम्भरा सिद्धिः साध्या मेधा धृतिकृतिः सुनीतिः संकृतिश्चैव कीर्तिता नरवाहिनी। पूजा विभाविनी सौम्या भोग्य भाग्भोगदायिनी शोभावती शाङ्करी च लोला माला विभूषिता। परमेष्ठी प्रिया चैव त्रिलोकी सुन्दरी माता नन्दा सन्ध्या कामधात्री महादेवी सुसात्विका। महामहिषदर्पघ्नी पद्ममालाघहारिणी विचित्रमुकुटा रामा कामदाता प्रकीर्तिता। पीताम्बरधरा दिव्या विभूषण विभूषिता दिव्याख्या सोमवदना जगत्संसृष्टिवर्जिता। निर्यन्त्रा यन्त्रवाहस्था नन्दिनी रुद्रकालिका आदित्यवर्णा कौमारी मयूरवरवाहिनी। पद्मासनगता गौरी महाकाली सुरार्चिता अदितिर्नियता रौद्री पद्मगर्भा विवाहना। विरूपाक्षा केशिवाहा गुहापुरनिवासिनी महाफला नवद्याङ्गी कामरूपा सरिद्वरा। भास्वद्रूपा मुक्तिदात्री प्रणतक्लेशभञ्जना कौशिकी गोमिनी रात्रिस्त्रिदशारी विनाशिनी। बहुरूपा सुरूपा च विरूपा रूपवर्जिता भक्तार्ती शमना भव्या भवभावविनाशिनी। सर्वज्ञानपरित्ताङ्गी सर्वासुरविमर्दिका पीकस्वनी सामगीता भवाङ्कनिलया प्रिया। दीक्षा विद्याधरी दीप्ता महेन्द्राहितपातिनी सर्वदेवमया दक्षा समुद्रान्तरवासिनी। अकलङ्का निराधारा नित्यसिद्धा निरामया कामधेनुर्बृहद्गर्भा धीमती मौननाशिनी। निःसङ्कल्पा निरातङ्का विनया विनयप्रदा ज्वालामाला सहस्राढ्या देवदेवी मनोमया। सुभगा सुविशुद्धा च वसुदेव समुद्भवा महेन्द्रोपेन्द्र भगिनी भक्तिगम्या परावरा। ज्ञानज्ञेया परातीता वेदान्तविषया मतिः दक्षिणादाहिका दह्या सर्वभूतहृदि स्थिता। योगमाया विभागज्ञा महामोहा गरीयसी सन्ध्या सर्वसमुद्भूता ब्रह्मवृक्षा श्रियादितिः। बीजाङ्कुरसमुद्भूता महाशक्तिर्महामतिः ख्यातिप्रज्ञावती संज्ञा महाभोगीन्द्रशायिनी। हिङ्कृतिः शङ्करी शान्तिर्गन्धर्वगणसेविता वैश्वानरी महाशूला देवसेना भवप्रिया। महारात्रि परानन्दा शची दुःस्वप्ननाशिनी ईड्या जया जगद्धात्री दुर्विज्ञेया सुरूपिणी। गुहाम्बिका गणोत्पन्ना महापीठा मरुत्सुता हव्यवाहा भवानन्दा जगद्योनिप्रकीर्तिता। जगन्माता जगन्मृत्युर्जरातीता च बुद्धिदा सिद्धिदात्री रत्नगर्भा रत्नगर्भाश्रया परा। दैत्यहन्त्री स्वेष्टदात्री मङ्गलैकसुविग्रहा पुरुषान्तर्गता चैव समाधिस्था तपस्विनी। दिवि स्थिता त्रिनेत्रा च सर्वेन्द्रियमनाधृतिः सर्वभूतहृदि स्था च तथा संसारतारिणी। वेद्या ब्रह्मविवेद्या च महालीला प्रकीर्तिता ब्राह्मणी बृहती ब्राह्मी ब्रह्मभूताघहारिणी। हिरण्मयी महादात्री संसारपरिवर्तिका सुमालिनी सुरूपा च भास्विनी धारिणी तथा। उन्मूलिनी सर्वसभा सर्वप्रत्ययसाक्षिणी सुसौम्या चन्द्रवदना ताण्डवासक्तमानसा। सत्त्वशुद्धिकरी शुद्धा मलत्रयविनाशिनी जगत्त्रयी जगन्मूर्ति स्त्रीमूर्तिरमृताश्रया। विमानस्था विशोका च शोकनाशिन्यनाहता हेमकुण्डलिनी काली पद्मवासा सनातनी। सदा कीर्तिः सर्वभूतशया देवी सतां प्रिया ब्रह्ममूर्तिकला चैव कृत्तिका कञ्जमालिनी। व्योमकेशा क्रिया शक्तिरिच्छा शक्तिः परागतिः शोभिका खण्डिका भेद्या भेदा भेदविवर्जिता। अभिन्ना भिन्न संस्थाना वशिनी वंशधारिणी। गुह्यशक्तिर्गुह्यतत्त्वा सर्वदा सर्वतोमुखी। भगिनी च निराधारा निराहारा प्रकीर्तिता। निरङ्कुशपदोद्भूता चक्रहस्ता विशोधिका। स्रग्विणी पद्मसम्भेदकारिणी परिकीर्तिता। परावरविधानज्ञा महापुरुषपूर्वजा। परावरज्ञा विद्या च विद्युजिह्वाजिताश्रया। विद्यामयी सहस्राक्षी सहस्रवदनात्मजा। सहस्ररश्मि सत्त्वस्था महेश्वरपदाश्रया। ज्वालिनी सन्मया व्याप्ता चिन्मया पद्मभेदिका। महाश्रया महामन्त्रा महादेव मनोरमा। व्योमलक्ष्मी सिंहरथा चेकितानामितप्रभा। विश्वेश्वरी भगवती सकला कालहारिणी। सर्ववेद्या सर्वभद्रा गुह्या दूढा गुहारणी। प्रलया योगधात्री च गङ्गा विश्वेश्वरी तथा। कामदा कनका कान्ता कञ्जगर्भप्रभा तथा। पुण्यदा कालकेशा च भोक्तृपुष्करिणी तथा। सुरेश्वरी भूतिदात्री भूतिभूषा प्रकीर्तिता। पञ्चब्रह्म समुत्पन्ना परमार्थार्थविग्रहा। वर्णोदया भानुमूर्तिर्वाग्विज्ञेया मनोजवा। मनोहरा महोरस्का तामसी वेदरूपिणी। वेदशक्तिर्वेदमाता वेदविद्या प्रकाशिनी। योगेश्वरेश्वरी माया महाशक्तिर्महामयी। विश्वान्तस्था वियन्मूर्तिर्भार्गवी सुरसुन्दरी। सुरभिर्नन्दिनी विद्यानन्दगोपतनुद्भवा। भारती परमानन्दा परावरविभेदिका। सर्वप्रहरणोपेता काम्या कामेश्वरेश्वरी। अनन्तानन्दविभवा हृल्लेखा कनकप्रभा। कुष्माण्डा धनरत्नाढ्या सुगन्धा गन्धदायिनी। त्रिविक्रमपदोद्भूता चतुरास्या शिवोदया। सुदुर्लभा धनाध्यक्षा धन्या पिङ्गललोचना। शान्ता प्रभा स्वरूपा च पङ्कजायतलोचना। इन्द्राक्षी हृदयान्तस्था शिवा माता च सत्क्रिया। गिरिजा च सुगूढा च नित्यपुष्टा निरन्तरा। दुर्गा कात्यायनी चण्डी चन्द्रिका कान्तविग्रहा। हिरण्यवर्णा जगति जगदन्त्रप्रवर्तिका। मन्दराद्रिनिवासा च शारदा स्वर्णमालिनी। रत्नमाला रत्नगर्भा व्युष्टिर्विश्वप्रमाथिनी। पद्मानन्दा पद्मनिभा नित्यपुष्टा कृतोद्भवा। नारायणी दुष्टशिक्षा सूर्यमाता वृषप्रिया। महेन्द्र भगिनी सत्या सत्यभाषा सुकोमला। वामा च पञ्चतपसां वरदात्री प्रकीर्तिता। वाच्यवर्णेश्वरी विद्या दुर्जया दुरतिक्रमा। कालरात्रिर्महावेगा वीरभद्रप्रिया हिता। भद्रकाली जगन्माता भक्तानां भद्रदायिनी। कराला पिङ्गलाकारा कामभेत्री महामनः। यशस्विनी यशोदा च षडध्वपरिवर्तिका। शङ्खिनी पद्मिनी सङ्ख्या साङ्ख्ययोगप्रवर्तिका। चैत्रादिर्वत्सरारूढा जगत्सम्पुरणीन्द्रजा। शुम्भघ्नी खेचराराध्या कम्बुग्रीवा बलीडिता। खगारूढा महेश्वर्या सुपद्मनिलया तथा। विरक्ता गरुडस्था च जगति हृद्गुहाश्रया। शुम्भादिमथना भक्त हृद्गौहरनिवासिनी। जगत्त्रयारणी सिद्धः सङ्कल्पा कामदा तथा। सर्वविज्ञानदात्री च नल्पकल्मषहारिणी। सकलोपनिषद्गम्या दुष्टदुष्प्रेक्ष सत्तमा। सद्वृतालोकसंव्याप्ता तुष्टिपुष्टिक्रियावती। विश्वामरेश्वरी चैव भुक्तिमुक्तिप्रदायिनी। शिवा धृता लोहिताक्षी सर्पमाला विभूषणा। निरानन्दा त्रिशूलासी धनुर्बाणादिधारिणी। अशेषधेयमूर्तिश्च देवतानां च देवता। वराम्बिका गिरे पुत्री निशुम्भविनिपातिनी। सुवर्णा स्वर्णलसिता नन्तवर्णा सदा धृता। शाङ्करी शान्तहृदया अहोरात्रविधायिका। विश्वगोप्त्री गूढरूपा गुणपूर्णा च गार्ग्यजा। गौरी शाकम्भरी सत्यसन्धा सन्ध्यात्रयी धृता। सर्वपापविनिर्मुक्ता सर्वबन्धविवर्जिता। साङ्ख्ययोगसमाख्याता अप्रमेया मुनीडिता। विशुद्धसुकुलोद्भूता बिन्दुनादसमादृता। शम्भुवामाङ्कगा चैव शशितुल्यनिभानना वनमाला विराजन्ती अनन्तशयनादृता। नरनारायणोद्भूता नारसिंही प्रकीर्तिता दैत्यप्रमाथिनी शङ्खचक्रपद्मगदाधरा। सङ्कर्षणसमुत्पन्ना अम्बिका सज्जनाश्रया सुवृता सुन्दरी चैव धर्मकामार्थदायिनी। मोक्षदा भक्तिनिलया पुराणपुरुषादृता महाविभूतिदाराध्या सरोजनिलया समा। अष्टादशभुजानादिर्निलोत्पलदलाक्षिणी सर्वशक्ति समारूढा धर्माधर्मविवर्जिता। वैराग्यज्ञाननिरता निरालोका निरिन्द्रिया विचित्रगहनाधारा शाश्वतस्थानवासिनी। ज्ञानेश्वरी पीतचेला वेदवेदाङ्गपारगा मनस्विनी मन्युमाता महामन्युसमुद्भवा। अमन्युरमृता स्वादा पुरन्दरपरिष्कृता अशोचा भिन्न विषया हिरण्यरजतप्रिया। हिरण्यजननी भीमा हेमाभरणभूषिता विभ्राजमाना दुर्ज्ञेया ज्योतिष्टोमफलप्रदा। महानिद्रा समुत्पत्तिरनिद्रा सत्यदेवता दीर्घा ककुद्मिनी पिङ्ग जटाधारा मनोज्ञधिः। महाश्रया रमोत्पन्ना तमः पारे प्रतिष्ठिता त्रितत्त्वमाता त्रिविधा सुसूक्ष्मा पद्मसंश्रया। शान्त्यतीतकलातीत विकारा श्वेतचेलिका चित्रमाया शिवज्ञानस्वरूपा दैत्यमाथिनी। काश्यपी कालसर्पाभ वेणिका शास्त्रयोनिका त्रयीमूर्तिक्रियामूर्तिश्चतुर्वर्गा च दर्शिनी। नारायणी नरोत्पन्ना कौमुदी कान्तिधारिणी कौशिकी ललिता लीला परावरविभाविनी। वरेण्याद्भुतमाहात्म्या वडवा वामलोचना सुभद्रा चेतनाराध्या शान्तिदा शान्तिवर्धिनी। जयादिशक्तिजननी शक्तिचक्रप्रवर्तिका त्रिशक्तिजननी जन्या षट्सूत्रपरिवर्णिता। सुधौतकर्मणाराध्या युगान्तदहनात्मिका सङ्कर्षिणी जगद्धात्री कामयोनिः किरीटिनी। ऐन्द्री त्रैलोक्यनमिता वैष्णवी परमेश्वरी प्रद्युम्न जननी बिम्ब समोष्ठी पद्मलोचना। मदोत्कटा हंसगति प्रचण्डा चण्डविक्रमा वृषाधीशा परात्मा च विन्ध्या पर्वतवासिनी। हिमवन्मेरुनिलया कैलासपुरवासिनी चाणूरहन्त्री नितिज्ञा कामरूपा त्रयीतनुः। व्रतस्नाता धर्मशीला सिंहासननिवासिनी वीरभद्रादृता वीरा महाकालसमुद्भवा। विद्याधरार्चिता सिद्ध साध्याराधितपादुका श्रद्धात्मिका पावनी च मोहिनी अचलात्मिका। महाद्भूता वारिजाक्षी सिंहवाहनगामिनी मनीषिणी सुधावाणी वीणावादनतत्परा। श्वेतवाहनिषेव्या च लसन्मतिररुन्धती हिरण्याक्षी तथा चैव महानन्दप्रदायिनी। वसुप्रभासु माल्याप्त कन्धरा पङ्कजानना परावरावरारोहा सहस्रनयनार्चिता। श्रीरूपा श्रीमती श्रेष्ठा शिवनाम्नी शिवप्रिया श्रीप्रदा श्रीतकल्याणा श्रीधरार्धशरीरिणी। श्रीकलानन्तदृष्टिश्च ह्यक्षुद्रारातिसूदनी रक्तबीजनिहन्त्री च दैत्यसङ्गविमर्दिनी। सिंहारूढा सिंहिका स्या दैत्यशोणितपायिनी सुकीर्ति सहिताच्छिन्न संशया रसवेदिनी। गुणाभिरामा नागारी वाहना निर्जरार्चिता नित्योदिता स्वयं ज्योतिस्वर्णकाया प्रकीर्तिता। वज्रदण्डाङ्किता चैव तथामृतसञ्जीविनी वज्रच्छन्ना देवदेवी वरवज्रस्वविग्रहा। माङ्गल्या मङ्गलात्मा च मालिनी माल्यधारिणी गन्धर्वी तरुणी चान्द्री खड्गायुधधरा तथा सौदामिनी प्रजानन्दा तथा प्रोक्ता भृगुद्भवा। एकानङ्गा च शास्त्रार्थ कुशला धर्मचारिणी धर्म सर्वस्ववाहा च धर्मा धर्मविनिश्चया। धर्मशक्तिर्धर्ममया धार्मिकानां शिवप्रदा विधर्मा विश्वधर्मज्ञा धर्मार्थान्तरविग्रहा। धर्मवर्ष्मा धर्मपूर्वा धर्मपारङ्गतान्तरा धर्मोपदेष्ट्री धर्मात्मा धर्मगम्या धराधरा कपालिनी शाकलिनी कलाकलितविग्रहा सर्वशक्ति विमुक्ता च कर्णिकारधराक्षरा कंसप्राणहरा चैव युगधर्मधरा तथा युगप्रवर्तिका प्रोक्ता त्रिसन्ध्याध्येयविग्रहा स्वर्गापवर्गदात्री च तथा प्रत्यक्षदेवता आदित्या दिव्यगन्धा च दिवाकरनिभप्रभा पद्मासनगता प्रोक्ता खड्गबाणशरासना शिष्टा विशिष्टा शिष्टेष्टा शिष्टश्रेष्ठप्रपूजिता शतरूपा शतावर्ता विततारा समोदिनी सूर्येन्दुनेत्रा प्रद्युम्न जननी सुष्ठुमायिनी सूर्यान्तरस्थिता चैव सत्प्रतिष्ठत विग्रहा निवृत्ता प्रोच्यते ज्ञान पारगा पर्वतात्मजा कात्यायनी चण्डिका च चण्डी हैमवती तथा दाक्षायणी सती चैव भवानी सर्वमङ्गला धूम्रलोचनहन्त्री च चण्डमुण्डविनाशिनी योगनिद्रा योगभद्रा समुद्रतनया तथा देवप्रियङ्करी शुद्धा भक्तभक्तिप्रवर्धिनी त्रिनेत्रा चन्द्रमुकुटा प्रमथार्चितपादुका अर्जुनाभीष्टदात्री च पाण्डवप्रियकारिणी कुमारलालनासक्ता हरबाहूपधानिका विघ्नेशजननी भक्त विघ्नस्तोमप्रहारिणी सुस्मितेन्दुमुखी नम्या जया प्रियसखी तथा अनादिनिधना प्रेष्ठा चित्रमाल्यानुलेपना कोटिचन्द्रप्रतीकाशा कूटजालप्रमाथिनी कृत्या प्रहारिणी चैव मारणोच्चाटनी तथा सुरासुरप्रवन्द्याङ्घ्रिर्मोहघ्नी ज्ञानदायिनी षड्वैरी निग्रहकरी वैरिविद्राविणी तथा भूतसेव्या भूतदात्री भूतपीडा विमर्दिका नारदस्तुतचारित्रा वरदेशा वरप्रदा वामदेवस्तुता चैव कामदा सोमशेखरा दिक्पालसेविता भव्या भामिनी भावदायिनी स्त्री सौभाग्यप्रदात्री च भोगदारोगनाशिनी व्योमगा भूमिगा चैव मुनिपूज्यपदाम्बुजा वनदुर्गा च दुर्बोधा महादुर्गा प्रकीर्तिता। फलश्रुतिः इतिदं कीर्तिदं भद्र दुर्गा नाम सहस्रकम् त्रिसन्ध्यं यः पठे नित्यं तस्य लक्ष्मी स्थिरा भवेत्। ग्रहभूतपिशाचादि पीडा नश्यत्य संशयम् बालग्रहादिपीडाया शान्तिर्भवति कीर्तनात्। मारिकादिमहारोगे पठतां सौख्यदं नृणाम् व्यवहारे च जयदं शत्रुबाधानिवारकम् दम्पत्योकलहे प्राप्ते मिथ प्रेमाभिवर्धकम् आयुरारोग्यदं पुंसां सर्वसम्पत्प्रदायकम् विद्याभिवर्धकं नित्यं पठतामर्थसाधकम् शुभदं शुभकार्येषु पठतां शृणुतामपि यः पूजयति दुर्गां तां दुर्गा नाम सहस्रकैः पुष्पैः कुङ्कुमसम्मिश्रैः स तु यत्काङ्क्षते हृदि तत्सर्वं समवाप्नोति नास्ति नास्त्यत्र संशयः। यन्मुखे ध्रियते नित्यं दुर्गा नाम सहस्रकम् किं तस्येतरमन्त्रौघैः कार्यं धन्यतमस्य हि दुर्गा नाम सहस्रस्य पुस्तकं यद्गृहे भवेत् न तत्र ग्रहभूतादि बाधा स्यान्मङ्गलास्पदे तद्गृहं पुण्यदं क्षेत्रं देवी सान्निध्यकारकम्। एतस्य स्तोत्रमुख्यस्य पाठकश्रेष्ठमन्त्रवित् देवतायाः प्रसादेन सर्वपूज्य सुखी भवेत्। इत्येतन्नगराजेन कीर्तितं मुनिसत्तम गुह्याद्गुह्यतरं स्तोत्रं त्वयि स्नेहात् प्रकीर्तितम्। भक्ताय श्रद्धधानाय केवलं कीर्त्यतामिदम् हृदि धारय नित्यं त्वं देव्यनुग्रहसाधकम्। इति श्रीस्कन्दपुराणे स्कन्दनारदसंवादे हिमायै नमः। उमायै दुर्गा सहस्रनामस्तोत्रं सम्पूर्णम्।